सर्वविघ्नोपशान्तये। विघ्नं विघ्नन्ति सततं विश्वक्सेनं तवाश्रये। व्यासं वसिष्ठनप्तारं क्षत्रे पौत्रमकल्मषं पराशरात्मजं वन्दे सुखदातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसार विमुच्यते नमस्तस्यै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। वैशम्पायन उवाच। धर्मानशेषेण पावनानि सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरमुवाच। किमेकं दैवतं लोके किं वाप्येकं परायणम्। अर्चन्तः प्राप्नुर्मानवाः शुभम्। को धर्म सर्वधर्माणां परमो मतः किं जपन्मुच्यते जन्तुः जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चय्य नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्तुवन्यमस्यं च यजमानस्यमेव च। अनादिनिधनं सर्वलोकमहेश्वरम्। लोकाध्यक्षं सुवन्यत्यं सर्वदुःखादिको भवेत्। लोकनाथं महाभूतं सर्वभूतभवेद्भवम्। एष मे सर्वधर्माणां धर्मो धर्मो मतः। किं जपन्मुच्यते परमं यः परमं यो महद्ब्रह्म। दैवतं देवतानां च भूतानां यो वयः पिता। यस्यैतं प्रलयं यान्ति पुनरेव युगक्षये। विष्णो नाम सहस्रं मे शृणु पापभयावहम्। परिगीतानि तानि भक्ष्यामि भूतये। छन्दोऽनुष्टुप्तदा देवो भगवान् देवकी सुतः। हृदयं तस्य शान्तस्ते विनियुज्यते। अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। श्री वेदव्यासो भगवान् ऋषिः। श्री महाविष्णु परमात्मा देवता। देवकी नन्दन श्रेष्ठेति शक्तिः। देव इति परमो मन्त्रः। शङ्खबृन्दन्द्रकी चक्रीति कीलकं। गदाधर इत्यस्त्रं। गदाङ्गपाणिरक्षोभ्य इति नेत्रम्। आनन्दं परब्रह्मेति योनिः। विश्वरूप इति ध्यानम्। विश्वं विष्णुर्वषट्कारो इति रङ्गुष्कवहामः।